ॐ श्री गणेशाय नमः। श्री वेदपुरुषाय नमः। श्री गुरुचरणकमलेभ्यो नमः। अथ षडङ्गन्यास। ॐ मनोज्योतिर्जुखता माजस्य बृहस्पतिर्जज्ञामि मन्दानो त्वारिष्ठं जज्ञागुंसामि मन्दधातु विश्वे देवास इहमादयन्तामो प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधाजनानां प्रतिधेनुमिवायति मुखासम्मा जवा इव प्रभयामुज्जिहानाः प्रभानवः शिश्रतेनागमर्च। ॐ शीर्षे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निम्मा कविगुंसं राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि देवर्मराक्षादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात शम्बाहुभ्यान्धमधिशम्पतत्रैर्द्या वा भूमि जनयन् देव एकः। ॐ नेतत्रयाय वौषट्। ॐ मानस्तो केतनये मान आयुकिमानो गोघुमानो अश्वे गुरीरिकः मानो वीरान्मुद्रगामिनो वधीरविघ्मन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमनरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ प्रथमोऽध्यायः। हरिः ॐ मा गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप्जगत्यानुष्टुप्पङ्क्त्या सह बृहत्तुष्णीः काकुत्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सस्तोमाः सछन्दस आवृतः सप्रमारिकयः सप्तदैव्याः पूर्वे काम्बन्तामनुदृश्य धीरा अन्वालेभिरे रतियो नरस्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तु सुप्तसतथैवैति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिणो जज्ञे कृणवन्ति विदधे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतजेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु
जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन जिज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो गुङ्गी यस्मिन् प्रतिष्ठिता रत्नाभाविवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिर्स्वानिव जन्मरुग्यान्ये नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। अथ द्वितीयोऽध्यायः। हरिः ॐ मा सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्मितवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उदामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेह भवत्पुनः ततो विक्वं विक्रामत्शासनानसने अभि ततो विराडजायत विराजो अधिपूरुषः स जातो अत्यरिचर पश्चात् भूमिमथो पुरः तस्माद्या सर्वभूतः संभिदं बृहदाज्यं पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याशजे तस्माद्या सर्वभूतरिचः सामानि यज्गिरे छन्दागुंसि यज्गिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजगिरे तस्माज्जाता अजावयः तं यज्ञम्बरैः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च ये यत्पुरुषं यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पद्भ्यागुंशूत्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षपुंसीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमृतिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाज्ञमतन्वत वसन्तोऽस्यासीदाजङ्घ्रिग्मैर्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा यज्ञन्तन्वाना अपघ्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभितः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधरूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतसुर्वनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्
यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीष्यते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण। अथ तृतीयोऽध्यायः। हरिः ॐ आशुः शिशानो वृषभो न भीमो घनाघनः क्षोभर्षधरीणाम् शङ्क्रन्दनो निमिष एकवीरः शतपुंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना जित्कारेण दुष्यवनेन जिष्णुना तदिन्द्रेण जयत तत्सहध्वं युधो नर इघुवस्तेन विष्णा स इघुवस्तैः सनिखङ्गिभिर्वशी सकृष्टा स युध इन्द्रो गणेन सपुंसृष्टोमपाबाहु सदृग्धन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोऽहमितरा अपबाधमानः प्रभञ्जन्सेनाः प्रमीडो युधाय यन्नस्माकमेध्य विदारथानाम् बलविद्यायस्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसुतवा सहोजा जैत्रविन्द्ररथमातिष्ठगोविद गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमजप्रमीणन्तमोजसा इव पुंसजाता अनुवीरयध्वमिन्द्रपुंसकायो अनुसपुंरध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रीतनाकाडिभ्योऽस्माकपुंसेन अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणादित्यः पुर एतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुताग्निसर्ध उग्रह्म महामनसाम्भुवनच्यमानां घोघो देवानां जयतामुदस्तात् उद्धरिकयमघवन्नायुधान्विस्वत्वनां मामकानां मनापुंसि उद्वित्रहन्वाजिनां वाजिनान्नुद्रथानां जयतां जन्तुघोकाः अस्माकमिन्द्रः समृते कुध्वजे कुस्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताः वेखु अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान् परेः अभिप्रेहि निर्दहतु शोकैरन्धेनामृतास्तमसा सचन्ताम् अवशिष्टा परापदशरभ्ये ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य स्वमामीकान् कञ्चनोक्षिकः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु वाहवो नाधिक्या यथा सत असौ जासेना मरुतः परे कामपेदिन ओजसा स्पर्धमाना ताङ्गोहत तमसा पव्रजेन यथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मच्छतु विश्वाः शर्मच्छतु मर्माणि देवर्मणाच्छादयामि सोमस्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते क्रीडोतु जयन्तन्त्वानुदेवा मदन्तु। अथ चतुर्थोऽध्यायः। हरिः ॐ विभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधद्यपता वविहृतम् वातजूतो जो अभिरक्षत्मनः प्रजाः पुपोघपुरुधा विराजति उद्यञ्जातवेदशं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम्
जेनापावकचक्षसा भूरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावध्वर्यो आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं विघ्नधायं येन शिद्रं देवानाम् तं विघ्नधा पूर्वथा विश्वते मथा ज्येष्ठता तिम्बरहिगतगुंसुर्विदम् प्रतीचीनं वृजनन्दो हसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं मे नश्योदयत्प्रश्निगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यशशिशुन्नविपरामतिभिरिहन्ति शिद्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तसुखस्य आन इडा विविदधे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सधानो विश्वं जगदभिपृथिवे मनीखा जदद्यगच्छ वृत्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिष्कृदसि सूर्य विश्वमाभासिरोचनम् तसूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तः हरितः सदस्ताद्रात्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरुपस्थे अनन्तमन्यदृशदस्य पायः कृष्णमन्यधरितः सम्भरन्ति वर्महा असि सूर्यबलादित्यमहा असि महस्ते सतो महिमा वनस्य तेद्धा देव महा असि वत्सूर्य सर्वसा महा असि शद्रा देव महा असि मन्ना देवानाम सूर्यः पुरोहितो बिभुक्ष्योतिरलाभ्यम् श्रायन्त इव सूर्यं विश्वेन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अत्या देवा उदिता सूर्यस्य निरगुंहसः पिबृता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् अथ पञ्चमोऽध्यायः हरिः ॐ नमस्ते रुद्रमन्यव उतोत इघवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिजागशीः यामिघुङ्गिरिसन्तहस्ते विभर्गस्तवे शिवाङ्गिरित्रतां कुर्माहि गुंसीः पूरुखं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदश्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिघक अहिश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः पराशुव असौ यस्ताम्रो अरुण उदबभ्रुः सुमङ्गलः जे जैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेण ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृणयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अतो जे अस्य स्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्याम्म जास्यते हस्तैकवः पराता भगवो वप
विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इगव आभुरस्य निगङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इकुदिस्तवारे अस्मन्निधेहितम् अवदत्य धनुष्टपुंसहस्राक्षसते कुरे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नाथताय विष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुदमानो अर्भकं मान उक्षन्तमान उक्षितं मानो वधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुदरीरिघः मानस्तो एतनये मान आयुखिमानो गोकुमानो अश्वे कुरीरिघः मानो वीरानुरभामिनो वधीढविक्मन्तः शतमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सर्पिञ्जराय त्विखीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्ताये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नाय दया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निगङ्गिणे ककुभायस्ते नानां पतये नमो नमो निजेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निगङ्गिण इगुदिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यो ग्रीकुन्दानां पतये नमः नम उष्णीक्षिणे गिरिचराय कुलुञ्चानां पतये नमो नम इगुमध्यो धन्वायिभिश्चवो नमो नम आतन्वानेभ्यः प्रतिदधानेभिश्चवो नमो नम आयच्छद्भ्यो श्रुतिभिश्चवो नमो नमो विसृजद्भ्यो विद्युद्भिश्चवो नमो नमः स्वपद्भ्यो जागृतभिश्चवो नमो नमः शयानेभ्य आसीनेभिश्चवो नमो नमः तिष्ठद्भ्यो धावद्भिश्चवो नमो नमः सभाभ्यः सभापतिभिश्चवो नमो नमो श्वेभ्यो श्वपतिभिश्चवो नमो नम आव्याधिनीभ्यो विविध्यन्तिभिश्चवो नमो नम उगुणाभिस्त्रिगुंहतिभिश्चवो नमो नमो गणेभ्यो गणपतिभिश्चवो नमो नमो व्रातेभ्यो व्रातपतिभिश्चवो नमो नमो कृष्येभ्यो कृष्णपतिभिश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभिश्चवो नमो नमो रथिभ्यो अरथेभिश्चवो नमो नमः क्षत्रिभ्यः संग्रहीतृभिश्चवो नमो नमो महद्भ्यो अर्भकेभिश्चवो नमः नमस्तक्षभ्यो रथकारेभिश्चवो नमो नमः कुलालेभ्यः कर्मारेभिश्चवो नमो नमो
निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगायुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय शशितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो नीदुष्टमाय चेकुमते च नमो ऋषवाय च वामनाय च नमो बृहते च वर्धीयसे च नमो वृद्धाय च समृद्धे च नमो ज्ञाय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षिम्याय च नमः श्लोक्याय च वर्षान्याय च नम उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुलिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च उल्याय च नमः शक्याय च फेन्याय च नमः शिखत्याय च प्रवाहजाय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुरस्तये च नम इरिण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो हृदयाय च निवेक्ष्याय च नमः काट्याय च गह्वरिष्ठाय च नमः सुख्याय च हर्याय च नमः पागुंसप्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुर्माणाय च विघ्नते च नम आगीदते च प्रगीदते च नम इकुर्भ्यो धानुकृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानाग्हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विचिणत्केभ्यो नम आनिरतेभ्यः
द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां मा भेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महेमतीः जथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाः भेखजी शिवा रुद्रस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतुर्विणक्तिपरित्वेकस्य दुर्मतिरघायोः अवस्थिरामघवद्भस्तनुकमेढुस्तोकायतनयाय मृड मेढुष्टमशिवतमशिवो नः शुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आजलपिनाकं विप्रदागहि विगिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयोन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंज्ञाता सहस्राणि जे रुद्रा अधिभूम्याम् ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्प्रणवेन्तरिक्षे भव अधि ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठादिवगुं रुद्रा उपस्थिताः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रुतिकण्ठाः सर्वा अधः क्षमाचराः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये पदां पतिरक्षय ऐलपिता आयुर्जुधः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिडः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि येन्ने भुवि विद्यन्ति पात्रे भुविवतो जनान्न ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश भूयाग्मुसश्च दिशो रुद्रावितस्थिरे ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जेदिविजेकां वर्गमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणयन्तु ते जन्तिक्मो यश्च नो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेकां वात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणयन्तु ते जन्तिक्मो यश्च नो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृणयन्तु ते जन्तिक्मो यश्च नो द्वेष्टितमेकाञ्जम्भे दद्मः अथ षष्ठोऽध्यायः हरिः ॐ वायगुं सोमवते तव मनस्तानो गोबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुकस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमः जवते वन्द्र्यम्बकं यथा नो वस्य श्रेयसस्करद्यथानो व्यवसाययात
भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेख्यै त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जयामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वापि नागावसः कृतिवासा अहिगुंषन्नः शिवोतिः त्रायुगञ्जमदग्नेः कश्यपस्य त्रायुगं वा यद्देवे त्रायुगं तन्नो अस्तु त्रायुगं शिवो नामाशिष्वदितिस्ते पिता नमस्ते अस्तु मामाहिगुंषीः निवर्तयाम्यायुगेन्नाद्याय प्रजननाय राय भोगाय सुप्रजास्त्वाय सुवीर्याय अथ सप्तमोऽध्यायः हरिः ॐ उग्रस्य भीमस्य ध्वान्तस्य धूनिश्च शासहमाश्च विवाच विक्षिपः स्वाहा अग्निगुंहृदयेन शनिगुंहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवन् जग्ना सर्वं मदस्नाभ्यामीशानं मन्युना महादेवमन्तः पशव्येनोग्रन्देवं मनुष्ठुना वसिष्ठानुः शृङ्गीनिगोचाभ्याम् उग्रं लोहितेन मित्रपुंसो भृतेन रुद्रन्दो भृतेनेन्द्रं पत्रीणेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठभुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जकृच्छस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा अष्टमोऽध्यायः हरिः ॐ वायुश्च मे प्रथवश्च मे प्रयतिश्च मे प्रशितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जिज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जिज्ञेन कल्पन्ताम् ओजश्च मे सहश्च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परो गुंहि च मे शरीराणि च आयुश्च मे जडा च मे जिज्ञेन कल्पन्ताम् ज्येष्ठञ्च आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे मश्च मे जेमा च मे महिमा च मे
वरिमा च मे प्रतिमा च मे वर्खिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्ताम् ऋतं च मे मृतं च मे स्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जिज्ञेन कल्पन्ताम् क्षञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविडं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जज्ञेन कल्पन्ताम् ऊर्ग च मे शूलिता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे शपीतिश्च मे कृतिश्च मे वृष्टिश्च मे दैत्यं च म औद्भिद्यं च मे जिज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे जश्च मे जज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविकश्च मे सुखं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माकाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जज्ञेन कल्पन्ताम् अग्निशम आपश्च मे वीरुदशम ओखधयश्च मे किष्टपत्याश्च मे किष्टपत्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्ञेन कल्पन्ताम् अग्निशम इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्ञेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंसुश्च मे इन्द्रजामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जज्ञेन कल्पन्ताम् आग्रयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्रश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्नीवतश्च मे हारियोजनश्च मे जज्ञेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणे च मे भूतवृश्च म आधवनीयश्च मे वेदिश्च मे वरश्च मे वभृतश्च मे स्वगागा
द्वारश्च मे जिज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे वलयः चत्वरयोदिशश्च मे जिज्ञेन कल्पन्ताम् प्रेतञ्च ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टिवे बृहद्रथन्तरे च मे जिज्ञेन कल्पन्ताम् एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे म एकाविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जिज्ञेन कल्पन्ताम् चतस्रश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे सतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे विंशतिश्च मे द्वात्रिंशश्च मे खत्रिंशश्च मे चत्वारिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे जिज्ञेन कल्पन्ताम् रविश्च मे द्वितीयवाच मे द्वितीयौहि च मे पञ्चाविश्च मे दिवसश्च च मे दुर्जवाच मे दुर्जौहि च मे जिज्ञेन कल्पन्ताम् पष्टवाच मे पष्टौहि च उषा च मे वसा च ऋकवश्च मे वेहश्च मे नवाश्च मे धेनुश्च मे जिज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रजवाय स्वाहा बीजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पदये स्वाहा हेनमुग्धाय स्वाहा मुग्धाय वै नगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते नानिव्याय जन्तासि मन ऊर्जे त्वाभिष्टैर्त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां सूर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्सामश्च प्रियश्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा शान्त्यध्यायः हरिः ॐ मारिजं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं चक्षुषो हृदयस्य मनसो वादितृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य स्पतिः भूर्भुवः स्वः गायत्री मन्त्रः ॐ कायानक्षत्र आभुवदूति सदा वृधः सखा काया सतिष्ठया वृका तस्त्वा सत्यो मदानामगुंष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता चरित्रीणाम् शतं भवास्यूतिभिः कया स्वन्य ऊत्याभिप्रमन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति षण्णो अस्तु द्विपदे षञ्चतुःपदे षण्णो मित्रः शं वरुणः षण्णो भवतुर्यमा
शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवता गुंसन्नस्तपतु सूर्यः शन्नः कनिकृतदेवः पर्जन्यो अभिवर्धतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणारातहव्या शन्न इन्द्रा पूषणा वाजसातौ समिन्द्रा सोमासुविताय संयोः शन्नो देवीरविषय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः श्योना पृथिविनो भवान् क्षराणि वेशानि गच्छानः सर्मसप्रताः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसतस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजसक्षयाय जिन्वथ आपो जनयथा जनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि द्विते त्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्य हं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे द्विते त्रिगुंहमा चोक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्त्वर्चिके अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु यतः श्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु षण्णः गुरुप्रयाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् द्वेष्टिजञ्च वयं दुःखमः तचक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतमुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश शरदः शतात् अथ स्वस्ति प्रार्थना मन्त्राध्यायः हरिः ओं मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधि उपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः तृप्तेस्थो विष्णोः शिवरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवीत्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा ॐ शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुगेनाद्याय प्रजननाय राय स्पोकाय सुप्रजास्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्न आशुभ ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे गाम्वा एकवेदानागुरसो यत्साम सर्वे कामे वैनमे तद्वेदानागुरसेनाभिकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां न मम श्रीशां सदाशिवार्पणमस्तु ॐ श्रीशां सदाशिवार्पणमस्तु।